ईशानस्तुति व्यास उवाच प्रजापतीनां प्रथमं तेजसं पुरुषं प्रभुं भुवनं भूर्भुवं देवं सर्वलोकेश्वरं प्रभुं ईशानं वरदं पार्थ दृष्टवानसुशङ्करं तं गच्छ शरणं देवं वरदं भुवनेश्वरं महादेवं महात्मानमीशानं जटिलं शिवम् तक्षं महाभुजं रुद्रं शिखिनं चीरवाससं महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरं जगद्योनिं जगद्वीपं जयिनं जगतो गतिं विश्वात्मानं विश्वसृजं विश्वमूर्तिं यशस्विनं विश्वेश्वरं विश्वनरं कर्मणामीश्वरं प्रभुं शम्भुं स्वयम्भुं भूतेशं भूतभव्यभवोद्भवं योगं योगेश्वरं सर्वं सर्वलोकेश्वरेश्वरं सर्वश्रेष्ठं जगच्छेष्ठं वरिष्ठं परमेष्टिनं लोकत्रयविदातारमेकं लोकत्रयाश्रयं सुदुर्जयं जगन्नाथं जन्मं मृत्युजरातिगम् ज्ञानात्मानं ज्ञानगम्यं ज्ञानश्रेष्ठं सुदुर्विधं दातारं चैव भक्तानां प्रसादविहितान् वरान् तस्य पारिषधा दिव्या रूपैर्नानावृदैर्विभो वामना जटिलामुण्डा ह्रस्वग्रीवामहोदराः महाकायामहोत्साह महाकर्णास्थतापरे अनन्यैर्विकृतैर्पादैः पार्था वेषैश्चवै कृतैदृश्यै स महादेवः पूज्यमनोमहेश्वरः स शिवस्थात तेजस्वी तेग्रतः तस्मिन् घोरे सदा पार्था सङ्ग्रामे लोमहर्षणे द्रौणिकर्णकृपैर्गुप्तं महेश्वासहि प्रहारिभिः कस्तां सेनां तदा मनसापि प्रदर्शयेत् ऋते देवान्महेश्वासाद् बहूरूपान्महेश्वरात् स्थातुमुत्सहते कच्छिन्न तस्मिन्नग्रतः स्थिते न हि भूतम् समम् तेन त्रिषु लोकेषु विद्यते गन्धेनापि हि सङ्ग्रामे तस्य क्रुद्धस्य शत्रवः विसञ्ज्ञा वेपन्ति च पतन्ति च तस्मै नमस्तु कुर्वन्तो देवास्तिष्ठन्ति वै दिवि यो चान्ये मानवालोके ये च स्वर्गजितो नराः ये भक्तं वरदं देवं शिवं रुद्रमुपा उमापतिम् इह लोके सुखम् प्राप्यते यान्ति परमां गतिं नमस्कुरुष्व कौन्तेया तस्मै शान्ताय वै सदा रुद्राय शितिकण्ठाय कनिष्ठाय सुवर्चसे कपर्दिनेकराळाय हर्यक्षवरदाय च रक्तकेशाय सदृत्ते शङ्कराय च काम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय कनिष्ठाय सुवर्चसे भास्कराय सुतीर्थाय देवदेवाय रंहसे बहुरूपाय शर्वाय प्रियाय प्रियवाससे ऊष्णीषिणे सुवक्त्राय सहस्राक्षाय मीडुषे गिरिशाय सुशान्ताय पतये चीरवाससे हिरण्यबाहवे राजन्नुग्राय पतये दिशां पर्जन्यपतये चैव भूतानां पतये नमः वृक्षाणां पतये चैव गवाञ्च पतये तथा वृक्षैरावृतकायाय सेनान्ये मध्यमाय च श्रुवहस्ताय देवाय धन्विने भार्गवाय च बहुरूपाय विश्वस्य पतये मुञ्जवाससे सहस्रशिरसे चैव सहस्रनयनाय च सहस्रबाहवे चैव सहस्रचरणाय च शरणं गच्छ कौन्तेया वरदं भुवनेश्वरम् उमापतिं विरूपाक्षं दक्षयज्ञनिबर्हणं प्रजानाम् पतिमव्यग्रं भूतानां पतिमव्ययं कपर्दिनं वृषावर्तं वृषानाभं वृषध्वजं वृषदर्पं वृषपतिं वृषशृङ्गं वृषशर्भं रुशा वृषाङ्कं वृषभोदारं रुशा वृषभं वृषभेक्षणं वृषायुधं वृषशरं वृषभूतं महेश्वरं महोदरं महाकायं द्विपीचर्मनिवासिनम् लोकेशं वरदं मुण्डं ब्रह्मण्यं ब्राह्मणप्रियं त्रिशूलपाणिं वरदं खड्गचर्मतरं शुभं पिनाकिनं खण्डपर्शुं लोकानां पतिमीश्वरं प्रपद्ये देवमीशानां शरण्यं चीरवाससं नमस्तस्ते सुरेशाय यस्य वैश्रवणसखा सुवाससे नमो नित्यं सुव्रताय सुधन्विने धनुर्धराय देवाय प्रियधन्वाय धन्विने धन्वन्तराय धनुषे धन्वाचार्याय ते नमः उग्रायुधाय देवाय नमः सुरवराय च नमोऽस्तु बहुरूपाय नमस्ते बहुधन्विने नमोऽस्तु स्थानवे नित्यं नमस्तस्ते सुधन्विने नमोऽस्तु त्रिपुरघ्नाय बघ्नाय च वै नमः वनस्पतीनां पतये नराणां पतये नमः मातॄणां पतये चैव गणानां पतये नमः गवां चपतये नित्यं यज्ञानां पतये नमः अपां च पतये नित्यं देवानां पतये नमः पूष्णो दन्तविनाशाय त्रक्षाय, वरदाय च हराय नीलकण्ठाय स्वर्णकेशाय वै नमः ईति श्री महाभारते द्रोण पर वनी ईशानस्तुतिहि